శ్రీ గురుభ్యో నమః, శ్రీ మాత్రే నమః. నవరాత్రుల్లో నాలుగో రోజు కూష్మాండదేవిని పూజిస్తారు. అయితే కూష్మాండాదేవికి సంబంధించిన మంత్రాన్ని మనం జపం చేయడం వల్ల మంత్రం సాధన మార్గంలో వచ్చే అడ్డంకులు తొలగిస్తుంది దేవి, మరియు మన జీవితాల్లో మంచి శ్రేయస్సు తీసుకువస్తోంది. మన ఆధ్యాత్మిక ప్రయాణంలో మంత్ర సాధనలో అడ్డంకులు వస్తూ ఉంటాయి. ఆ అడ్డంకులు తొలగిపోవాలి అంటే కూష్మాండాదేవిని మనం ఆరాధించాలి. అయితే నాలుగో రోజైన కూష్మాండాదేవి అవతారానికి సంబంధించిన ఆ మంత్ర ఉచ్చారణ చేసి ఆ అమ్మ అనుగ్రహాన్ని పొంది శ్రేయస్సు పొందుదాం. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సుర సంపూర్ణ కలసం రుధిరాప్లుతమేవ చ దధానా హస్త పద్మాభ్యాం కూష్మాండా శుభదాస్తు మే. సురసంపూర్ణకలసం। रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरसम्पूर्णकलशं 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 रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां। कूष्माण्डा शुभदास्तु मे। सुरसम्पूर्णकलशं रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां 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 కూష్మాండా శుభదాస్తు మే. సురసంపూర్ణకలసం రుధిరాప్లుతమేవ చ దధానా హస్తపద్మాభ్యాం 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 కూష్మాండా శుభదాస్తు మే. సురసంపూర్ణకలసం रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। सुरसम्पूर्णकलशं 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 रुधिराप्लुतमेव च दधाना हस्तपद्माभ्यां कूष्माण्डा शुभदास्तु मे। ॐ शान्तिः शान्तिः शान्तिः। ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.